दशमस्कन्धः अथ षष्टितमोऽध्यायः 66th chapter रागं माण्डु। श्रीशुक उवाच नन्दव्रजं गते रामे करोषाधिपतिर्नृप वासुदेवोऽहमित्यज्ञो दूतं कृष्णाय प्राहिनोत् त्वं वासुदेवो भगवान् अवतीर्णो जगत्पतिः इति प्रस्तोभितो बालैः मेन आत्मानमच्युतं दूतं च प्राहिणोन्मन्दः कृष्णाय व्यक्तवर्त्मने द्वारकायां यथा बालो नृपो बालकृतो बुधः दूतस्तु द्वारकामीत्य सभायाम् आस्थितं प्रभुं कृष्णं कमलपत्राक्षं राजसन्देशमब्रवीत् वासुदेवावतीर्णोऽहम् एक एव न चापरः भूतानामनुकम्पार्थं त्वनुमित्याभिधां त्यज यानि त्वम् अस्मच्चिन्नानि मौद्याद्वर्षिसात्वत त्यक्त्वैहि मां त्वं शरणं नो चेत् देहि ममाहवम्। श्रीशुकोवाच कत्तरं तदुपाकर्ण्य पौण्ड्रकस्याल्पमेधसः उग्रसेनादयस्तभ्या उच्चकैः जगसुस्तदा उवाच दूतं भगवान् परिहासकथा मनु उत्सक्ष्ये मूढशिन्नानि येस्त्वमेवं विकर्तसे मुखं तदभिधायाज्ञ कङ्ककृद्रवटैर्वृतः शयिष्यसे हतस्तत्र भविता शरणं शृणाम् इति दूतस्तदाक्षेपं स्वामिने सर्वमाहरत्। कृष्णोऽपि रथमास्ताय काशीपम् उपजगामः पौण्ड्रकोऽपि तद्युद्योगम् उपलभ्य महारथः क्षौहिणीभ्यां संयुक्तः निश्चक्रामपुरा धृतम् तस्य काशीपतेर्मित्रं पार्ष्टिग्राहोऽन्वयान् नृप अक्षौहिणीभिः तिसृभिः पश्यत् पौण्ड्रकं हरिः शङ्कान्यगदाश्रीवत्साद्युपलक्षितम् बिभ्राणं कौस्तुभमणिं वनमाला विभूषितम् कौशेय वाससी पीते वसानं गरुडध्वजम् अमूल्यमौल्याभरणं स्फुरन् मकरकुण्डलम् दृष्ट्वा तम् आत्मनस्तुल्यवेषं कृत्रिममास्तीतं यथा नटं रङ्गगतं विजहासवृषं हरिः शूलैर्गदाभिः परिगैः शक्तिरिष्टिप्रासतो मरैः हसिभिः पट्टिशैर्बाणैः प्राहरन्नरयो हरिम् कृष्णस्तु तत्पौण्ड्रक काशिराजयोः बलं गचस्यन्दनवाजिपत्तिमत् गदासि चक्रेषु विरार्दयद्वृशं यथा युगान्ते हुतभुक् पृथक् प्रजाः आयोधनं दद्रतवाजिकुञ्जरद्विपत्करोष्ट्रैः हरिणावखण्डितैः बभूचितं मोदवहं मनस्विनामा क्रीडनं भूतपतेरिवोल्बणम् अतः पौण्ड्रकं शौरिः भो भो पौण्ड्रक यद्भवान् दूतवाक्येन मामाह तान्यस्त्राणि उत्सृजामि ते यादृश्ये विधानं मे यत्त्वयाज्ञामृषादृतं व्रजामि शरणं तेऽद्य यदि नैच्छामि संयुगम् इति क्षिप्त्वा शितैर्बाणैः विरतीकृत्य पौण्ड्रकं शिरोविश्चत् यथाङ्गेन वज्रेण इन्द्रो यथा गिरेः तथा काशीपते कायाचिर उत्कृत्य पत्रिभिः व्यपातयत् काशीपुर्यां पद्मकोशमिवानिलः एवं मत्सरिणं गत्वा पौण्ड्रकं ससकं हरिः द्वारकामाविशत् सिद्धैः गीयमान कथामृतः स नित्यं भगवद्ध्यानप्रध्वस्ताखिलबन्धनः बिभ्राणश्च हरे राजन् स्वरूपं तन्मयो भवत् शिरः पतितमालोक्य राजद्वारे सकुण्डलं किमिदं कस्य वा वक्त्रम् इति संशिशिरे जनाः राख्यः काशीपते ज्ञात्वा महिष्यः पुत्रबान्धवाः पौराश्चाताराजन् नाथनाथेति प्रारुदन् सुदक्षिणः तस्य सुदः कृत्वा संस्थाविधिं पितुः निहत्य पितृहन्तारं यास्यामि अपचितिं पितुः इत्यामनाविसन्धाय सौपाध्यायो महेश्वरं सुदक्षिणः अर्चयामास परमेन समाधिना प्रीतो विमुक्ते भगवान् तस्मै वरमदाद्भवः पितृहन्त्रिवदोपायं सवव्रे वरमीप्सितं दक्षिणाग्निपरिचर ब्राह्मणैः समर्पिजम् अभिचार विधानेन स वाच अग्निः प्रमथैर्वृतः सारयिष्यति संकल्पम् अब्रह्मण्ये प्रयोजितः इत्यादिष्टः तथा चक्रे कृष्णायाभिचरन्रतौ ततोऽग्निरुत्थितः कुण्डान् मूर्तिमान् अतिभीषणः तत्तताम्रशिकाश्वश्रुः अङ्गारोद्गारिलोचनः दंश्रोऽग्रभुकुटीदण्ड कठोरास्य स्वजिह्वया आलिहन् स्विक्किरीनग्नो विदुन्दन् त्रिशिखं ज्वलन् पद्भ्यां तालप्रमाणाभ्यां कम्पयन् नवनीतलम्
सोऽभ्यदावते वृतो भूतैः द्वारकां प्रदहन् दिशः तम् आविचारदहनम् मायान्तम् द्वारकौकसः विलोक्य तत्र सुसर्वे वरदाहे मृगायताक्षैः सभायां क्रीडन्तम् भगवन्तम् भयातुराः त्राहि त्राहि त्रिलोकेश वन्ये प्रदहतः पुरम् श्रुत्वा तज्जनवैक्लव्यम् दृष्ट्वा स्वानां च साध्वसम् शरण्यः सम्प्रहस्याः मा वैष्टेति अवितास्म्यहम् सर्वस्यान्तर्बहिः साक्षीकृत्या माहेश्वरीम् विभुः विज्ञाय तद्विघातार्थम् पार्श्वस्थम् चक्रमादिशत् तत्सूर्यकोटिप्रतिमम् सुदर्शनम् जाज्वल्यमानम् प्रलयानलप्रभम् स्वतेजसाकम् कुपोतरोदसी चक्रम् मुकुन्दास्त्रमथाग्निमार्दयत् कृत्यानलप्रतिघतः सरथाङ्गपाणेः अस्त्रौजसा स नृपभग्नमुखो निवृत्तः वाराणसी परिसमेत्य सुदक्षिणम् तम् सरित्विज्ञनम् समदहत् स्वकृतोऽभिचारः चक्रम् च विष्णोः तदनुप्रविष्टम् वाराणसीम् साटसभालयापणा स गोपुर अट्टालक गोष्ठ कोष्ठ सङ्कुला स कोशहस्त्यश्वरदानशाला दग्ध्वा वाराणसीं सर्वा विष्णोः चक्रम् सुदर्शनम् भूयः पार्श्वम् पादिष्टते कृष्णस्याकृष्टकर्मणः य एतत् श्रावयेन्मर्त्य उत्तमश्लोकविक्रमम् समाहितो वा शृणुयात् सर्वपापैः प्रमुच्यते इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे पौण्ड्रकादिवधो नाम षष्ठीतमोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।